व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इतिहामुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः यथा जानन्ति सर्वे साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि प्रथमसूत्रस्य ज्ञाप्रातिपदिकात् इत्यस्य व्याख्यानं भवति। पूर्वदिने तत्र अयमेव विषयः तत्र विचार्यते यत् ज्ञाप्रातिपदिकात् एतेषां तत्र एतस्य अधिकारस्य विषये तत्र किं प्रयोजनमस्ति इति विचारः चलति। तत्र अनेके प्रयोजनविशेषाः तत्र दर्शिताः, तेषां तत्र निराकरणमपि भाष्यकृता कृतम्। अधुना तस्यैव प्रयोजनविषये अत्र उत्तरं वदति। अत्र वार्तिककारः ज्ञाप्रातिपदिकग्रहणम् अंग भ पद संज्ञार्थम्। अत्र ज्ञाप्रातिपदिकग्रहण अतएव कृतम् अत्र यत् अंग संज्ञा स्यात्, भ संज्ञा स्यात्, पद संज्ञा स्यात्। ज्ञाप्रातिपदिकग्रहणं क्रियते अंग भ पद संज्ञार्थम्। अंग भ पद संज्ञाः ज्ञाप्रातिपदिकस्य यथा स्युः, अर्थात ज्ञंत रूप प्रकृतेः, आवंत रूप प्रकृतेः एवं प्रातिपदिक रूप प्रकृतेः अंग संज्ञा स्यात्। स्वादिषु प्रत्ययेषु परेषु एवं भव संज्ञा स्यात्, पद संज्ञा वा स्यात्। एतदर्थं ज्ञाप्रातिपदिकस्य एतस्य अत्र कथनं वर्तते। प्रश्नः भवति क्व पुनः इह अंग भ पद संज्ञार्थेन ज्ञाप्रातिपदिकग्रहणेन अर्थः। अर्थात् ज्ञाप्रातिपदिकस्य भ संज्ञायाः, अंग संज्ञायाः, पद संज्ञायाः कुत्र तथा प्रयोजनं प्रयोगे वर्तते यत्र एतदर्थम् एतस्य कथनस्य प्रयोजनमत्र तदर्थम् अत्र करणीयम्। यथा उच्यते तत्र टावादिषु यथा टाप् प्रत्यय भवति, टाप् टाप् चाप् गीम् गीस् गीन् ऊं ति स्फ इत्यादि एते त्रिषु प्रत्ययाः तेषु परेषु अत्र एताः संज्ञाः भवन्ति। तदर्थम् एतद् वर्तते। निराकरोति भाष्यकारः नैतद् अस्ति प्रयोजनम्। अत्र प्रयोजनं नास्ति। कथम्? ग्रहणवद्भ्यः टावादयः विधीयन्ते। ग्रहणवद्भ्यः इत्यस्य किं तात्पर्यम्? एतस्य तात्पर्यं येषां तत्र उपादानं ग्रहणं वर्तते तत् ग्रहणं तस्य साक्षात् यथा अजाद्यतष्टाप् एवं रूपेण एवं जो है टिड्ढाणे इत्यादि रूपेण तेषां तथा कथनं वर्तते। तो तेषां तथा प्रकृति विशेषाणां कथनात् ताभ्यः अत्र टवादयः भवन्ति। तो ग्रहणवद्भ्यः टावादयः विधीयन्ते यथा उगितः ङी भवति। एवं तत्र अदन्तात् अजादिगण पठितात् तत्र टाप् भवति, अतश्टाप् भवति। यतत् शब्द रूपं गृह्यते तस्मात् उत्पत्तिः तस्य इत्याह संज्ञा भविष्यन्ति।
अर्थात ये प्रत्ययः टावादयः कथिताः तत्र तादृशी प्रकृति अपि कथिता वर्तते। तो याभ्यः प्रकृतिभ्यः ये प्रत्ययः विधीयन्ते तेषां तथा कथनं वर्तते। प्रकृतिबोधनार्थं तत्र पृथक्तया ज्ञाप प्रातिपदिकात् इत्यस्य आवश्यकता नास्ति इत्यर्थः। एतस्य तात्पर्यं कैयटः कथयति ग्रहणम् उपादानं तच्च क्वचित् साक्षात् यथा अजादितष्टाप् इति अजादीनां क्वचित् संज्ञाद्वारेण यथा अत्रैव अकारेण अदन्तानाम् अर्थात अजातष्टाप् इत्यत्र अकारान्तानां क्वचित् अनुबन्ध निर्देशोपलक्षित संज्ञा निर्देशेन यथा उगतस्य इति। अत्र स्थिरथाभिधायी शब्दः आक्षिप्तः अकारेण उक इति च विशेष्यते। एवं अत्र तथा विधानमस्ति। अतः न काचन आवश्यकता वर्तते ज्ञाप प्रातिपदिकस्य इत्यस्य। अग्रे तत्र उच्यते अथापि कश्चित् अग्रहणः एवमपि कश्चित् तत्र अग्रहण तत्र अग्रहणम् एवमपि न दोषः। स्त्रियां टावादयः विधीयन्ते यत्तत् शब्द स्वरूपं स्त्रियां वर्तते तस्मात् उत्पत्ति तस्य इत्याह संज्ञा भविष्यन्ति। तो स्त्रियां टावादयः स्त्रियार्थे विधीयन्ते। तो स्त्र्यर्थवाचकाः ये शब्दाः वर्तन्ते तेभ्यः स्त्रीत्वे द्वित्वे तत्र टावादयः वर्तन्ते। अतः यादृशं यत् शब्दस्वरूपं वर्तते तत्र स्त्रियां यत् शब्दस्वरूपं वर्तते तस्मात् अत्र टावादीनाम् उत्पत्तिः भवति। तस्य प्रकृतस्य तथा भूतस्य शब्दस्य एताः अंगादयः संज्ञाः भवितुमर्हन्ति। अतः न कश्चन दोषः एवम् अत्र भवति। अग्रे तत्र कहते अणादिषु तर्हि अत्र अणादयः भवन्तु ताभ्यः प्रकृतिभ्यः एतदर्थम् अत्र ज्ञाप प्रातिपदिकात् इत्यस्य अधिकारस्य आवश्यकता वर्तते। उच्यते अणादयो अपि ग्रहणवद्भ्यः विधीयन्ते। अर्थात येषां तथा तत्र प्रकृतिनां प्रकृतिविशेषाणां तत्रापि चर्चा अस्ति कथनमस्ति। यथा गर्गादिभ्यो यय नडादिभ्यः फक एवं रूपेण नडादिगणानां गर्गादिगणानां तत्र तादृशं तत्र तेषां कथनं वर्तते ग्रहणं वर्तते। तेभ्यः तैते प्रत्ययः विधीयन्ते। तत्रापि एतेषां प्रकृतिविशेषाणां कथनस्य आवश्यकता नास्ति। तत्तत् शब्द रूपं तत्र गृहीते तस्मात् उत्पत्तिः तस्य एताः संज्ञा भविष्यन्ति। अथापि कश्चित् अग्रहण यत्र तत्र एवमपि यत्र कस्यचित् ग्रहणं नास्ति तत्र भवेन्नाम यथा अत्र तस्यापत्यम् इति सूत्रं वर्तते। तत्र कस्यापि ग्रहणं नास्ति। एवमेव तत्र जातः इति वर्तते तत्र भावः इति वर्तते। एवं रूपेण तत्र तेन प्रोक्तम् इति वर्तते। अत्र कस्यचित् प्रकृते तथा तत्र ग्रहणं नास्ति। एवं तदर्थं तत्र एतत् स्यात्। उच्यते एवमपि न दोषः। अपत्यादिषु अर्थेषु अणादयः विधीयन्ते। अपत्यादिषु अर्थेषु अणादयः विधीयन्ते। तो यत्तत् शब्द रूपम् अपत्यादिषु अर्थेषु वर्तते तस्मात् उत्पत्ति तस्य एता संज्ञा भविष्यन्ति। अत्र यस्मात् कस्मादपि शब्दस्वरूप यत्कमपि शब्दस्वरूपम् अपत्यादिषु अर्थेषु वर्तते तस्मात् अत्र एते अणादयः प्रत्ययः भविष्यन्ति। तेषु अणादिषु परेषु एतेषु तत्र एताः संज्ञा भविष्यन्ति। अतः तदर्थमपि ज्ञाप प्रातिपदिकस्य इत्यस्य अधिकारः नास्ति आवश्यकता नास्ति स्यात्। तदा उच्यते स्वार्थिकेषु तर्हि स्वार्थिका ये प्रत्ययः। तो स्वार्थिका ये प्रत्ययः तेषां तु तथा कश्चन अर्थ विशेषः उद्दिष्टः नास्ति। अतः तत्र कथं प्रवृत्तिः स्यात् कस्मात् प्रवृत्तिः स्यात् एतदर्थम् अत्र ज्ञाप प्रातिपदिकात् इत्यस्य अधिकारस्य आवश्यकता वर्तते इति कश्चन ब्रूते चेत् तर्हि उच्यते स्वार्थिका अपि ग्रहणवद्भ्यः विधीयन्ते। स्वार्थिका प्रत्ययः ग्रहणवद्भ्यः अर्थात् तत्रापि प्रकृतिविशेषस्य कथनं वर्तते। यथा अत्र यवादिभ्यः कन् प्रग्रादिभ्यः अण् अत्रापि ये तत्र ये यथा यथा
प्रकृतयः तत्र कथिताः सन्ति तद्वाचकं यत् शब्दस्वरूपं तत् गृह्यते तस्मात् एतेषां प्रत्ययानाम् उत्पत्तिः भविष्यति विधानं भविष्यति एताः संज्ञाः तस्य भविष्यन्ति तदर्थमपि तस्य आवश्यकता नास्ति। अग्रे उच्यते यस्तर्हि अग्रहणः यत्र कुत्रापि ग्रहणं तथा नास्ति यथा शुक्लतमः शुक्लतरः कृष्णतमः कृष्णतरः अत्र कथं स्यात् तदर्थम् अत्र ज्ञाप्रातिपदिकस्य तत्र आवश्यकता वर्तते। तदा उच्यते अत्रापि न तावत् शुक्लः तावत् शुक्लतरः प्रकृष्टः शुक्लः शुक्लतरः यत्तत् शब्दरूपं प्रकृष्टे वर्तते तस्माद् उत्पत्तिः तस्य एताः संज्ञा भविष्यन्ति। अर्थात् यावत् शुक्लः तावत् शुक्लतरः प्रकृष्टः शुक्लः शुक्लतरः एवं रूपेण प्रकृष्टादि अर्थेश यः शब्दः वर्तते तत्र एते तरत्व प्रत्ययाः तथा भवितुमर्हन्ति तेषां तेषु प्रत्ययेषु परेषु एतेषाम् अंगसंज्ञा पदसंज्ञा भवसंज्ञा भविष्यति तदर्थमपि ज्ञाप्रातिपदिकात् इत्यस्य प्रयोजनं नास्ति इति समाहितवान् भाष्यकारः। तदा उच्यते तत्र स्यादिषु तर्हि अर्थात एकत्वादिषु अर्थेषु स्वादिषु तर्हि स्वादयः अर्थात सु औजस इत्यादि ये प्रत्ययाः भवन्ति तदर्थं तत्र ज्ञाप्रातिपदिकस्य आवश्यकता वर्तते। स्वादिषु तर्हि एकत्वादिषु अर्थे स्वादो विधीयन्ते यत्तत् शब्दः शब्दरूपम् एकत्वादिषु अर्थे तस्मात् उत्पत्तिः तस्य एताः संज्ञा भविष्यन्ति। अर्थात स्वादि विधानार्थमपि एतस्य अधिकारस्य आवश्यकता नास्ति। कथमिति चेत् तत्र ते स्वादि प्रकृतयः या सन्ति ता यदा एकत्वादिषु अर्थेषु वर्तन्ते तदा तेभ्यः स्वादि प्रत्ययः विधीयन्ते। एकत्वादिषु अर्थेषु वर्तमानाः याः प्रकृतयः ताभ्यः स्वादयः विधीयन्ते। तो यह शब्दः तत्र एकत्वादिषु अर्थेषु वर्तते तेभ्यः एते प्रत्ययाः स्युः तस्मात् एतेषां प्रत्ययानां तस्मात् विधानं स्यात् तदर्थम् एताः संज्ञाः भविष्यन्ति तदर्थमपि ज्ञाप्रातिपदिकात् इत्यस्य प्रयोजनं नास्ति इत्येवं तत्र एतस्य खण्डनं कृतवान् भाष्यकारः। उच्यते कथं पुनः इह उच्यमानाः स्वादयः एकत्वादिषु अर्थेषु शक्याः विज्ञातुं प्रश्नः भवति। एताः तत्र स्वादयः एकादिषु अर्थेषु उच्यमानाः कथं तथा वक्तुं शक्यते। उच्यते एकवाक्यत्वात् एकं वाक्यं तच्चेदं च एकं वाक्यं एकवाक्यतया यद्येकं वाक्यं तच्चेदं किमर्थं नानादेशस्थं क्रियते कौशलमेतत् आचार्यो दर्शयति यदेकं वाक्यं नानादेशस्थं करोति अन्यदपि किंचित संग्रहीष्यामि। अर्थात एक वाक्यत्वात् एकं वाक्यं भवति यथा नारायण तत्र सौजस्यमौक्तिः तो प्रथमायाः एकत्वविवक्षायां प्रथमाइकवचनं सु इति भवति एवं रूपेण एकवाक्यता विधानं जायते। एकवाक्यत्वात् एकं वाक्यं तच्चेदं च यद्येकं वाक्यं तच्चेदं च किमर्थं नानादेशस्थं क्रियते नानादेशस्थं कथं क्रियते अत्र एकवाक्यत्व विषये। तदा उच्यते कौशलमात्रम् एतत् आचार्यः कौशलमात्रं दर्शयति अत्रापि भवितुमर्हति अत्रापि भवितुमर्हति एवं कौशलमात्रम् एतत् आचार्यो दर्शयति यदेकं वाक्यं सन् नानादेशस्थं करोति अन्यदपि किञ्चित् संग्रहीष्यामि अन्यदपि एतस्मिन् विषये किञ्चित् संग्रहणं करिष्यामि। अन्यदपि इत्यस्य किं तात्पर्यम् इति विषये तत्र कैयटः वदति तिङ् विधिवाक्येनापि सह एकवाक्यत्वं यथा स्यात् इत्येवम् अर्थम् अत्र वर्तते। अङ्गानां प्रधान सन्निधौ उपदेशार्हाणां प्रकरणोत्कर्षेण उपदेशः सर्वप्रधान सम्बन्धार्थः एवं कैयटः तस्य व्याख्यानं कृतवान्। अग्रे पुनः कथयति
वार्तिककारः यच्छयोश्च लुगर्थम, यत् प्रत्ययस्य यत् इत्यस्य श इत्यस्य लुगर्थम लोपार लुग् विधानार्थम वर्तते। ज्ञाप प्रातिपदिक ग्रहणम अत्र करणीयम्। कंसीय परशब्दयो ययो लुक् च इति ज्ञाप प्रातिपदिकात् परस्य लुग् यथा स्यात् अक्रियमाणे ही ज्ञाप प्रातिपदिक ग्रहणे प्रकृतेरपि लुक् प्रसज्येत। अत्र किं स्यात्? प्रकृतेरपि लुक् प्रसज्येत। प्रकृतेः लोपः न भवेत्, केवलं प्रत्ययस्य लुक् भवेत्। एतदर्थम् अत्र ज्ञाप प्रातिपदिक ग्रहणं करणीयम्। पुनः शृण्वन्तु। अत्र यत् प्रत्ययस्य श प्रत्ययस्य लुगर्थम् अत्र ज्ञाप प्रातिपदिक ग्रहणं करणीयम्। यथा कंसीय परशब्दयोर् ययो लुक् च इत्यत्र ज्ञाप प्रातिपदिकात् इत्यस्य अधिकार यदा भवति तर्हि ज्ञाप प्रातिपदिकात् परस्य यत् इत्यस्य श इत्यस्य लुग् यथा स्यात्। यतो हि यदा ज्ञाप प्रातिपदिकात् इत्यस्य ग्रहणं न क्रियते तो अक्रियमाणे ही ज्ञाप प्रातिपदिक ग्रहणे प्रकृतेरपि लुक् प्रसज्येत। तो प्रकृतेः लुक् न भवेत् इति एतदर्थम् अत्र कंस शब्दः परोक्ष शब्दः तदवस्यापि प्रत्ययस्य लुक् स्यात्, अन्य प्रत्ययस्य लुक् भवेत्, अन्यस्य लुक् न स्यात्। उच्यते एतदपि प्रयोजनं नास्ति, एतदपि नास्ति प्रयोजनं। यथा परिभाषितं प्रत्ययस्य लुक् श्लू लुपः भवति, यतो हि अत्र प्रत्ययस्य लुक् श्लू भवति। यथा परिभाषितं कथितं वर्तते प्रत्ययस्य भविष्यति, अन्य प्रकृते न भविष्यति। एवमपि उकार सकारयोः प्रसज्येत्, उकार सकारयोः अपि तत्र स्यात्। यथा कमेशः कंसः परांस श्रीडाति इति परशुः, अत्रापि तत्र उकार शकारयोः परशु इति उकारस्य स्यात्। कंसः इति सकारस्य लोपः प्रसज्येत्। तदा उच्यते अत्र तथा न भवितुमर्हति। कथमिति चेत् उणादयो अव्युत्पन्नानि प्रातिपदिकानि, उणादयः ये सन्ति ते अव्युत्पन्नानि प्रातिपदिकानि। फलतः तत्र तेषां केवलं प्रकृतेरेव ग्रहणं भवति, तत्र प्रत्ययान्त स्वरूपस्य ग्रहणं न भवति। तत्र अव्युत्पन्नत्वात् अतः अत्र परोक्ष इति उकारस्य कंस इत्यत्र सकारस्य लोपः न भवितुमर्हेत् इति समाधानम् अत्र दत्तं। तदा अग्रे तत्र पुनः अत्र वार्तिकं वर्तते। वार्तिककारस्य वृद्धा वृद्ध वर्णस्वर ध्वज लक्षणे च प्रत्ययविधौ तत्संप्रत्ययार्थम्। अर्थात यथा वृद्ध शब्दः कश्चन वर्तते, अवृद्ध शब्दः वर्तते, अवर्ण भवति, उदात्त अनुदात्त स्वरित इत्यादेः ग्रहणं भवति, व्यच प्रातिपदिकात् तत्र कार्यं करणीयं भवति, प्रत्यय विधानं भवितुमर्हति। तस्य संप्रत्ययार्थम् अत्र ज्ञाप प्रातिपदिक ग्रहणं क्रियते। यथा वृद्धात् विषये वृद्धाच्छा इति सूत्रं वर्तते, एवं अवृद्धात् अपि कार्यं भवति। अवर्णान्तात् यथा अत इय इति भवति, अनुदात्तादि इति भवति, द्यच इत्यस्मात् भवति। तो अत्र वृद्ध इति पदेन कस्य ग्रहणम्? अवृद्ध, अवर्णान्त, अनुदात्त, अनुदात्तादि, द्यच एतेन कस्य ग्रहणं स्यात् चेत् ज्ञाप प्रातिपदिकात् इत्यस्य अधिकारः न स्यात्। एतदर्थम् एतत् आवश्यकं वर्तते, यतः एतेषां ग्रहणं स्यात्। फलतः तदर्थमेव अत्र ज्ञाप प्रातिपदिकात् इत्यस्य अधिकारः अत्र करणीयः एवं रूपेण अत्र व्याख्यातवान् भाष्यकारः अपि तत् शृणोति। अथ अक्रियमाणे ज्ञाप प्रातिपदिकात् कस्य एतानि विशेषणानि स्युः चेत् अत्र ज्ञाप प्रातिपदिकात् इति अधिकारः न क्रियते तर्हि एतानि विशेषणानि तत्र कस्य विशेषणानि एतानि स्युः। यतो हि प्रत्यार संबंध योग्यार्थाभिधायित्वात् ज्ञाप प्रातिपदिकस्यैव एतानि विशेषणानि भविष्यन्ति तर्हि कं स्यात्? तदा उच्यते तत्र अत्र कश्चन एकदेशी समाददाति। सिद्धांत भाष्यं तत् नास्ति। समर्थ विशेषणानि, यतो हि समर्थानां प्रथमा इत्यधिकारात् तत्र समर्थानां प्रथमात् वा इति अधिकार सूत्रं वर्तते। तो समर्थानां प्रथमात् इत्यधिकारात् विभक्ति मंत्रेण समर्थ्यानवगमात्
विभक्तन्तस्यैव विशेषणानि एतानि स्युः, अन्यस्य विशेषणानि न स्युः। तो ज्ञाप प्रातिपदिक हेतु सति तद उपादान सामर्थ्यात् तद विशेषणानि वृद्धादीनि भवन्ति इति तात्पर्यमेतस्य वर्तते। प्रश्नः भवति तत्र को दोषः चेत् समर्थ विशेषणानि स्युः तर्हि तत्दोषः कत्र वर्तते? तथा उच्यते उदीचां वृद्धादगोत्रात् इह च प्रसज्येत ज्ञानां ब्राह्मणानाम् अपत्यम् इति। ज्ञानां ब्राह्मणानाम् अपत्यम् अत्र ज्ञानां ब्राह्मणानाम् अपत्यम् इह च प्रसज्य ज्ञानां ब्राह्मणानाम् अपत्यम् अत्रापि प्रवृत्ति स्यात्। एतद्धि समर्थं वृद्धम्, एतद्धि समर्थं तद् वृद्धं भवति इति अनेन प्रतिपादितम्। इह च न स्यात्, कुत्र न स्यात्? ज्ञयोः ब्राह्मण्योः अपत्यम् अत्र न भवेत्। कथम्? एतद्धि समर्थम् अवृद्धं वर्तते इति एकः दोषः अत्र वृद्ध इत्यत्र दर्शितः वर्तते। अपरः दोषः अत्र दत्तते अवृद्धः प्राचामृवृद्ध्यात् फिन् बहुलम्। अत्र अवृद्धात् इति कार्यं भवति। इह च प्रसज्येत ज्ञयोः ब्राह्मणयोः अपत्यम् एतद्धि समर्थम् अवृद्धम् इह च न स्यात् ज्ञानां ब्राह्मणानाम् अपत्यम् एतद्धि समर्थं वृद्धम्, अतः अत्र न भवितुमर्हेत्। एवं अवर्ण विषये यथा अत इय भवति यैव स्यात् दक्षस्य अपत्यं दाक्षी एतद्धि समर्थम अकारान्तम् इह च न स्यात् दक्षयोः अपत्यं दक्षाणाम् अपत्यम् अत्र न भवितुमर्हेति यतोहि एतद्धि समर्थम अनवर्णान्तं वर्तते, वर्णान्तरं नास्ति। एवं अवर्ण विषये दोषः वर्तते। एवं स्वर विषये अपि अनुदात्ते रह भवति इह च प्रसज्येत वाचो विकारः त्वचः विकारः अत्र तु भवितुमर्हेत्, किन्तु अत्र एतद्धि समर्थम अनुदात्तादि, अत्र समर्थम अनुदात्तादि वर्तते, किन्तु इह न स्यात् सर्वेषां विकारः, अत्र सर्वेषां विकारः अत्र न भवितुमर्हेत्। एतद्धि समर्थम उदात्तादि भवति। एवं द्व्यज लक्षण द्व्यचष्ठन इति ठन प्रत्ययः द्वच वर्तते तत्र भवति। यथा वाचा तरति त्वचा तरति अत्र द्वच वर्तते वाचा त्वचा इति, अतः अत्र तु भवितुमर्हेत्। यतोहि एतद्धि समर्थं द्वच वर्तते, किन्तु इह न स्यात् घटेन तरति एतद्धि समर्थम अद्वच इति वर्तते। एवं अत्र एते दोषाः अत्र दत्ताः सन्ति। तदा उच्यते अस्ति पुनः समर्थ विशेषण से किंचित इष्टम संग्रहीतम भवति, अर्थात समर्थ विशेषण सति किंचित इष्टम संग्रहीतम भवति। किम अस्ति वा? एवं आहिषित अत्र केवलं दोषः एव सन्ति, दोषान्तमेव वर्तते। उच्यते अस्ति इत्याह। किमस्ति? साम्ना तरति वेम्ना तरति एतद्धि समर्थमपि द्वज इति ज्ञाप प्रातिपदिकात् ग्रहणम् अत्र करणीयम्। अग्रेपि तत्र उच्यते भवतु न अत्र ज्ञाप प्रातिपदिकात् इति ग्रहणं क्रियते, किन्तु अत्र ज्ञाप ग्रहणस्य तत्र किं प्रयोजनं? प्रातिपदिक ग्रहणस्य तु प्रयोजनम् आगतं, किन्तु ज्ञाप ग्रहणस्य किं प्रयोजनं? ज्ञाप ग्रहणं किमर्थं? न प्रातिपदिक इत्येव सिद्धेत्, प्रातिपदिक इत्येव सर्वत्र सिद्धं स्यात्। यतोहि ज्ञावादीनामपि तत्र विधानं प्रातिपदिकादेव, केवलं प्रातिपदिकात् इत्यस्य अधिकारः स्यात्, ज्ञाप इत्यस्य अधिकारः न स्यात्। किमर्थं ज्ञाप ग्रहणं वर्तते इत्यपि अत्र विचारः भवति। अथ ज्ञाप ग्रहणं किमर्थं? न प्रातिपदिकात् इत्येव सिद्धं। तदा उच्यते न सिद्ध्यति। कथम्? अप्रत्यय इति प्रातिपदिक संज्ञायाः प्रतिषेधः प्राप्नोति। अप्रत्ययः अर्थात यह ज्ञन्तः शब्दः वर्तते, यह आवन्तः शब्दः वर्तते, तस्य प्रातिपदिक संज्ञैव न स्यात्। कथं? तत्र प्रत्ययान्तत्वात् अप्रत्यय इत्युच्यते, अर्थात अर्थवत् अधातुर प्रत्ययः प्रातिपदिकमिति सूत्रे अप्रत्ययः अर्थात प्रत्ययान्त भिन्नः स्यात्, तस्य प्रातिपदिक संज्ञा। अत्र प्रातिपदिक संज्ञा न स्यात्, कथं स्वाद्युत्पत्तिः स्यात्? अप्रत्यय इति प्रातिपदिक संज्ञायाः प्रतिषेधः प्राप्नोति। यद्देव ज्ञाप ग्रहणे हेतुः त्युं ग्रहणमपि कर्तव्यम्।
यथा ज्ञाप इति वर्तते तथैव ऊङ् इति ति ऊङ् ग्रहणमपि यत्र कर्तव्यं स्यात् तौ अपि प्रत्ययौ वर्तेते। तदा उच्यते ति ग्रहणे तावत् वार्तम्, अर्थात ति ग्रहण विषये तु तत्र विचारः सञ्जातः। कथं? यतो ति इति यूनस्ति इति सूत्रेण ति प्रत्ययः भवति, तत्र तद्धितः इत्यस्य अधिकारः वर्तते। तो तद्धितस्य इत्यस्य कारणात् युतिः इति तद्धितान्तं भवति। तद्धितान्तत्वात् अत्र प्रातिपदिकसंज्ञा कृतद्धि समासासि सूत्रेण स्यात्, अतः तत्र न किमपि विचारणीयं भवति। तद्धितः प्रातिपदिकम् इति प्रातिपदिकसंज्ञा भविष्यति। तर्हि ऊङ् चापि वार्तम्, ऊङ् प्रत्ययान्तः यः वर्तते सोऽपि तद्धितान्तः स्यात्। उवर्णान्तात् ऊङ् विधीयते, तत्र एकादेशः स्यात्। अर्थात् तत्र किं नाम, तत्र एकादेशे सति तत्र एकादेशे कृते अन्तादिवद्भात् प्रातिपदिकसंज्ञा तत्र स्यात्। अरे तत्रापि प्रातिपदिकसंज्ञत्वं भवितुमर्हति, अतः तत्रापि न कश्चन दोषः। एवं चेत् उच्यते यद्देव ऊङ्गः अग्रहणे हेतुः तर्हि आपग्रहणमपि न कर्तव्यम्, तत्रापि सवर्णदीर्घः स्यात्, तत्रापि प्रकृतित्वं स्यात्। आवपि हि अकारान्ताद्विधि अकारान्ताद्विधि तत्र एकादेशे कृते अन्तवद्भावात् प्रातिपदिकसंज्ञा भविष्यति। तदा उच्यते यस्तर्हि अनकारान्तात् कृञ्चा उष्णिहा देवविषा अत्रापि भवति। अजादित्वात् तत्र प्रातिपदिक तत्र टाप् भवति, तर्हि तत्र किं स्यात्? अत्रापि अकारान्तात् वृत्तिः लक्ष्यते। कुञ्चा न लभेत् उष्णिः ककुभौ देविषं च मनुष्यविदा, अर्थात् एते अकारान्त शब्दापि श्रूयन्ते, अतः तत्र तथा भवितुमर्हेत्। तदा उच्यते इह तावत् उष्णिः ककुभौ इति आप एव तदुत्तरपदिकं ह्रस्वत्वम्, अर्थात् अत्र आवन्तात् एव एतत् स्वरूपं वर्तते शब्दस्य, तत्र औत्तरपदिकं ह्रस्वत्वम् अस्ति। इह खल्वपि देविषं च मनुष्यविषं चेति अत्र यत्र तो नास्ति विशेषः, अत्रापि कश्चन विशेषः नास्ति। अकारान्तात् अमः उत्पत्तौ सत्यां व्यञ्जनान्तात् वा, अत्र अकारान्तात् अत्र अमः उत्पत्तौ सत्याम् अत्र अथवा व्यञ्जनान्तात् वा एतत्र अकारे कृते सति, यथा अत्र देवविषम् अत्र अम् प्रत्ययस्य देवविषम् इति स्यात्, यथा मनुष्य विषम इति स्यात्, एवं रूपेण अम् प्रत्यय सति तादृशं स्वरूपं निष्पद्यते, न कश्चन दोषः इत्ययं विचारः अत्र समागतः। अस्मिन् विषये पुनः उच्यते यत्तावत् उच्यते इह तावत् उष्णीः ककुभौ इति आप एव औत्तरपदिकं ह्रस्वत्वम् इति। कथं भवति? संज्ञा छन्दसो रित्ये, तो संज्ञा छन्दसो इत्यनेन ह्रस्वः भवति। उच्यते नैषा संज्ञा नापि इदं छन्दः, इयं छन्दः अपि नास्ति संज्ञा अपि नास्ति, तर्हि कथं संज्ञा छन्दसो अत्र आपः ह्रस्वः स्यात्? यदप्युच्यते ये खल्वपि देवविषं च मनुष्यविषं च अत्रापि नास्ति विशेषः। अकारान्तात् अम् उत्पत्तौ सत्यां व्यञ्जनात् वा, अर्थात् अकारान्तात् अम् इति कृतेपि देवविषम् इति भवति, व्यञ्जनात् वा देवविषम् इति भवति, तत्रापि न कश्चन दोषः। स्वरे विशेषः इति उच्यते यद्यत्र व्यञ्जनाद् उत्पत्तिः स्यात् देव विषम इत्येवं स्वरः प्रसज्येत, अर्थात देव विषयत्य क प्रत्ययान्तत्वात् मूलजित्वात् देव विषय इति क प्रत्ययान्तः, तदा थाथादि स्वरेण अत्र अन्तोदात्तात् अत्र विभक्त्या सह एकादेशे उदात्तः भवति। एवं अत्र उदात्तता एवं देव विषम इत्यत्र तावत् क एष एवं विषयः, अर्थात एतस्य विषयः कः भवति इति प्रश्नः। तदा उच्यते इदं तर्हि पादोन्नस्याम् इति टावृचि इति सूत्रेण पादोन्नस्याम् टावृचि इति विधानं यद् वर्तते तस्तत्र आपग्रहणस्य प्रयोजनं वर्तते। तदा उच्यते तत्र छान्दसत्वात् भविष्यति, न काचित् आवश्यकता वर्तते तदर्थमत्र। उच्यते रिचि इति नेदं छन्दः विवक्षितम्, अर्थात् ऋक् इति पदेन छन्दः विवक्षितं न भवति। तर्हि किं विवक्षितं भवति? काठकं कलापकं मौदकं पैपलादिकम् एतद् विवक्षितं भवति।
किं तर्हि प्रत्ययार्थ विशेषण में अत्र यद विशेषण प्रत्ययार्थम वर्तते ऋक्च इति प्रत्ययार्थः भवति इति उच्यते। एतदपि प्रयोजनम् एतस्य नास्ति। पदशब्दः यः वर्तते अत्र पदशब्दः पादशब्दसमानार्थः पादशब्दसमानार्थः वर्तते। अर्थात् अत्र पादस्य वाचकः अत्र ऋचः पादः यः भवति। तो पदशब्दः पादशब्दसमानार्थः अकारान्तः अपि छन्दसि दृश्यते। केवलमेव नास्ति तत्र पदशब्दः तत् सकारान्तः केवलं प्रयुज्यते, अकारान्तो प्रयुज्यते। तस्याः सप्ताक्षरमेकं पदम्, तस्याः ऋचः सप्ताक्षरम् एकं पदम्। अत्र एकं पदम् अत्र एकपादः इत्यर्थः, एकः पादः इत्यर्थः वर्तते। तस्मात् उत्पत्तिर्भविष्यति। तदा उच्यते भवतु नाम अत्र दोषः न भवति, किन्तु यत्र टाब् प्रत्ययः भवति तत्र दोषः स्यात्। इदं तर्हि टाबुहाभ्याम् अन्यतरस्यां बहुराजा राजे बहुराजाः इति प्रयोगः भवति। अत्र कथम् एतस्य सिद्धिः स्यात्? तो अप्रातिपदिकत्वेपि प्रत्ययोत्पत्तिः इति स्यात्। एतत्सर्वं विचार्य अत्र सिद्धान्तं भाष्यं प्रवर्तते। ज्ञाप ग्रहणम् अनर्थकम् प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणात्। अत्र ज्ञाप ग्रहणम् अनर्थकं वर्तते, यतोहि यत् प्रातिपदिकग्रहणं वर्तते तत् लिंग विशिष्टस्यापि ग्रहणं कारयति। अतः अत्र न कश्चन दोषः। ज्ञाप ग्रहणं रतं किं कारणं? प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणात् प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणं भवति इति एषा परिभाषा कर्तव्या। अर्थात् तत्र ज्ञाप ग्रहणं व्यर्थीभूय कल्पयति प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणं प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणं भवति। अर्थात् तत्र प्रातिपदिकग्रहणे लिंग विशिष्टस्यापि ग्रहणं भवति एषा परिभाषा करणीया भवति। कः पुनः तत्र विशेषः? अर्थात् तत्र किं करणीयम्? एषा परिभाषा वा करणीया स्यात्, ज्ञाप ग्रहणं वा करणीयं स्यात्। उच्यते एषा वा परिभाषा क्रियते, ज्ञाप ग्रहणं वा उच्यते अवश्यम् एषा परिभाषा कर्तव्या। बहूनि एतस्याः परिभाषायाः प्रयोजनानि, यतो एतस्याः परिभाषायाः बहूनि प्रयोजनानि सन्ति। अतः अत्र एषा परिभाषा कर्तव्या, ज्ञाप ग्रहणं न करणीयम्। यद्यपि सामान्य रूपेण दृश्यते यत् अनया परिभाषया ज्ञाप ग्रहणस्य प्रत्याख्यानं भवति इति ज्ञातुं शक्यते, किन्तु अत्र एतद् बोधव्यं वर्तते यत् अत्र ज्ञाप ग्रहणमेव व्यर्थीभूय इमां परिभाषां कल्पयति। फलतः अत्र ज्ञाप ग्रहणमपि तत्र इमां परिभाषां यद् ज्ञापयति तद् ज्ञापनमेव ज्ञाप ग्रहणस्य प्रयोजनमत्र सिद्ध्यति इत्येव उक्त्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।